ॐ नीलाम्बरो नीलवपुः किरीटी रुद्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजसूर्यसुतः प्रसन्नः सदा ममस्याद्वरदः प्रशान्तः ब्रह्मोवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसौद्यकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ यमानुजः नासावैवस्वतः पातु मुखं मे भास्करः सदा सिग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु वसितस्तथा नाभिङ्ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीये कवचं पठे नित्यं न पीडा जायते क्वचित् इत्येतत्कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाश्रमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचौ सम्पूर्णम्।